ॐ ह्रीं षष्ठी देव्यै स्वाहा। नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः। शुभायै देवसेनायै षष्ठी देव्यै नमो नमः। वरदायै पुत्रदायै धनदायै नमो नमः। सुखदायै मोक्षदायै षष्ठी देव्यै नमो नमः। षष्ठ्यै षष्ठांशरूपायै सिद्धायै च नमो नमः। मायायै सिद्धयोगिन्यै षष्ठी देव्यै नमो नमः। सारायै शारदायै च परादेव्यै नमो नमः। बालाधिष्ठातृदेव्यै च षष्ठी देव्यै नमो नमः। कल्याणदायै कल्याण्यै फलदायै च कर्मणां प्रत्यक्षायै स्वभक्तानां षष्ठी देव्यै नमो नमः। पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठी देव्यै नमो नमः। शुद्धसत्त्वस्वरूपायै वन्दितायै सुरैर्नरैः हिंसाक्रोधवर्जितायै षष्ठी देव्यै नमो नमः। धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी। मानं देहि जयं देहि दिशो जहि महेश्वरी। धर्मं देहि यशो देहि आयुरारोग्यमेव च सर्ववाञ्छितदायिन्यै षष्ठी देव्यै नमो नमः। इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः। यशस्विनं च राजेन्द्रः षष्ठी देव्या प्रसादतः। षष्ठीस्तोत्रमिदं ब्रह्मन् यः शृणोति च वत्सरम् अपुत्रो लभते पुत्रं वरं सुचिरजीवनं। वर्षमेकं च यो भक्त्या सम्पूज्येदं शृणोति च सर्वपापाद्विनिर्मुक्ता महावन्ध्या प्रसूयते। वीरं पुत्रं च गुणिनं विद्यावन्तं यशस्विनं सुचिरायुष्यारोग्यवन्तं सूते देव्याः प्रसादतः। काकवन्ध्या च या नारी मृतवत्सा च या भवेत् वर्षं श्रुत्वा लभेत् पुत्रं षष्ठी देव्या प्रसादतः। रोगयुक्ते च बाले च पिता माता शृणोति चेत् मासेनमुच्यते बालः षष्ठी देव्या प्रसादतः। इति ते कथितं ब्रह्मन् षष्ठीमाहात्म्यमुत्तमं यच्छ्रुत्वा मनुजा लोके लभन्ते वाञ्छितं फलम्।